येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। यत्पर्यन्तम् उक्तवन्तः तस्यैदम् एतत् सर्वम् अस्तु। गोत्रचरणाद् उञ् इति तत्र एवमस्ति। इदानीं वयम् अग्रे गच्छामः। गोत्रचरणाद् उञ् इति अस्माभिः दृष्टं। तदनन्तरम् अग्रे गच्छामः। संघाङ्कलक्षणेषु अञ्ञीञाम् अण् अण् प्रत्यय विधायकं सूत्रम्। अण् प्रत्यय विधायकं सूत्रम्। अञ् यञ् इञाम् इति अञ्ञीञाम् इति अर्थात् किमस्ति? अञ्ञेञीञाम् इति अस्ति। संघ अंक लक्षणेषु संघ अंक लक्षणेषु आञ् येञीञाम् अञ् प्रत्ययः अञन्त यञन्त इञन्त इति त्रयम्। किं किमस्ति? अञन्त यञन्त इञन्त इत्यर्थे तत्र यञ् अञ् यञ् इञ् इति प्रत्ययत्रयं तत्र अस्ति। पञ्चम्यन्तः पञ्चम्यन्तेन विवरणम्यते। तत् पञ्चम्यन्तेन विवरणम्यते। अर्थात् अञन्तात् यञन्तात् इञन्तात् अण् स्यात् इति अस्ति। अण् स्यात् इति वदति चेदपि एतस्मिन् अर्थे अन्येपि प्रत्ययाः भवन्ति। तदग्रे वक्ष्यते। संघ अंग लक्षण यत्र अभिधेयः भवति। अंकमिति चिह्नमित्यर्थः। लक्षणमपि तदेव अस्ति। संघः संघशब्दः तर्हि समूहः इत्यर्थः। संघ इत्युक्ते समूहः इत्यर्थः। समूहः अनन्तरम् अंकः अनन्तरं लक्षणम् इत्येतेषु अर्थेषु यदाभिधेयः भवति ततः किं भवति? तादृश किं एतेभ्यः तादृश संघ अंक लक्षणेषु तत्रापि पुनः विशेषतया अञन्त इञन्त यञन्त शब्देभ्यः इत्यर्थः। अञन्त यञन्त अञन्ताद् यञन्ताद् इञन्ताद् च इत्यर्थः। मनोरमायां पश्यामः। मनोरमायां पश्यतु। संघाङ्क इति अञन्तात् यञन्तात् इञन्तात् च कस्मिन् अभिधेये? संघे अंके लक्षणे च तेषामिदं तस्य इदम् अथवा तेषामिदम् इदं त्वेन इत्युक्ते कः अर्थः? इदं त्वेन इति इदमित्यर्थे। इदमित्यर्थे अञन्ताद् इञन्ताद् संघे अंके लक्षणे च इदं त्वेन विवक्षिते अण् इत्यर्थः। अण् इत्यर्थः छस्य अपवादः इति उक्तम्। छस्य अपवादः। छस्य इति वृद्धाच्छः इति सूत्रेण यः छ प्रत्ययः उक्तः तस्य अपवादः इत्यर्थः। तत्र एकं वार्तिकमपि अस्ति।
तत्र किं वार्तिककारः किं वदति घोषग्रहणमपि कर्तव्यम् इति घोषग्रहणमपि कर्तव्यम् इत्युक्ते तत्र त्रयः शब्दाः दत्ताः सन्ति के सङ्घ अङ्क घो अङ्क अनन्तरं लक्षणमिति तेन सह कस्यापि ग्रहणं कर्तव्यम् इति वदति घोषशब्दस्यापि ग्रहणम् अस्मिन् गणे कर्तव्यम् इति वार्तिककारः तत्र उपसंख्यानं करोति वार्तिककारस्य मतमस्ति पश्यतु सङ्घ अङ्क लक्षण घोषेषु इति सूत्रं कर्तव्यम् इत्यर्थः तेन तिस्रः प्रकृतयः प्रत्ययार्थाः चत्वारः इति न यथासङ्ख्यम् अत्र यथासङ्ख्यविषयः नास्ति किमर्थम् अन्यथा तत्र पूर्वं किम् आसीत् तत्र सङ्घ अङ्क लक्षण इति शब्दत्रयम् अञ् यञ् अञन्त यञन्त अनन्तरम् इञन्त इति प्रत्ययत्रयम् आसीत् इञन्तात् तर्हि तत्र एवं भवितुमर्हति स्म अञन्तात् अञन्तात् सङ्घात् यञन्तात् चिन् अङ्कात् अथवा इञन्तात् इति तत्र लक्षणात् इति भवितुमर्हति स्म यथासङ्ख्यं भवितुमर्हति स्म कारणं तत्र प्रत्ययत्रयम् आसीत् अनन्तरं अभिधेयः त्रयम् आसीत् इति परन्तु इदानीं घोषशब्दोऽपि तत्र अन्तर्भूतः इति कृत्वा तत्र तथा विवक्षा नास्ति इदानीम् अर्थात् तत्र यथासङ्ख्यविवक्षा इदानीं नास्ति तत्र स्वाभाविकानुसारं यत्र ये प्रत्ययाः भवन्ति ते गृहीतव्याः तत्र एवं नास्ति एतस्मात् एषः प्रत्ययः भवति चेत् इति नियमः नास्ति यदा उदाहरणसङ्घशब्दात् यदा अञन्तसङ्घशब्दात् इत्येव तथा नास्ति अथवा इञन्तलक्षणशब्दात् इति तथा किमपि अत्र नास्ति तथा यथासङ्ख्यनियमः अत्र न प्रवर्तते इति अर्थः अत्र यथासङ्ख्यविषयः नास्ति अत्र सामान्यम् एवम् अस्ति यथासङ्ख्यविषयो अत्र यस्य विवक्षा नास्ति इति तस्य आशयः यथासङ्ख्यविवक्षा नास्ति तर्हि सूत्रार्थः स्पष्टः अञन्तात् यञन्तात् इञन्तात् च सङ्ख्ये अङ्के लक्षणे च इदं त्वेन विवक्षिते अण् इत्यर्थः छस्य अपवादः एषः छस्य अपवादः छ प्रत्ययस्य अपवादः इत्यर्थः उदाहरण घोष इति सङ्घाङ्गलक्षण घोषेषु इति सूत्रं कर्तव्यम् इत्यर्थः घोषशब्दस्य अपि तत्र उपसंख्यानं करणीयम् इति वार्तिककारस्य मतं तथा च तिस्रः प्रकृतयः प्रत्ययार्थाः चत्वारः इति न यथासङ्ख्यम् अत्र यथासङ्ख्यनियमः नास्ति इत्यर्थः तर्हि तत्र एकैकं किञ्चित् एकैकस्य उदाहरणं वयं पश्यामः उदाहरणे तु प्रथमम् उदाहरणमस्ति तत्र अञ् इत्यस्य उदाहरणमस्ति अञ्यन्तमस्ति बैदः इति शब्दः बैदः इति शब्दः अन्यप्रत्ययान्तशब्दः अस्ति बिदानां समूहः अथवा अङ्कः अथवा घोषः इत्यर्थे तत्र वस्तुतः बितशब्दात् बैद इति भवति बैद इति पूर्वमस्ति एव किमर्थं तत्र आनृष्यानन्तर्ये विदादिभ्यो अन्य इति सूत्रेण अन्यप्रत्ययः तर्हि तेषां समूहः इत्यर्थे तत्र बैदशब्दः इत्यस्य कः अर्थः भवति तत्र बिदानां समूहः वा बिदानाम् अङ्कः वा बिदानां घोषः वा इति बैदः बैदस्य इदम् इत्यर्थे तस्य इदं बैदस्य इदम् इत्यर्थे अनेन सूत्रेण अण् प्रत्ययः भवति बिदानां तत्र बैदः इति अञन्तप्रत्ययः अञन्तशब्दः तर्हि अञन्तशब्दः इति तत्र बैदशब्दात् अण् प्रत्ययः भवति चेत् तत्रापि एवमेव समानं भवति भेदः नास्ति रूपे तु भेदः नास्ति बैदः सङ्घो अङ्घो घोषो वा बैदः इति भवति सुप्रत्ययऋत्व अण् भवति चेदपि तत्र विशेषतया कोऽपि भेदः न भवति खलु
तत्र वृद्धिः तु अस्ति एव आदौ अनन्तरं यस्य इति च इति अकारलोपः भवति अण् भवति तत्र अकारः भवति वैद इत्येव रूपं भवति सुप्रत्ययरुक्तविसर्गे वैदः इति रूपं भवति तत्र भेदः नास्ति लक्षणम् इति नपुंसकलिङ्गे अस्ति चेत् वैदम् इति नपुंसकलिङ्गे रूपं भवति तदेव वैदं लक्षणं यदा तस्य इदं वैदस्य इदं लक्षणं वैदस्य इदं लक्षणम् इति नपुंसकलिङ्गे अस्ति चेत् वैदम् इति नपुंसकलिङ्गरूपं भवति वैदम् इति भवति यजन्तस्य उदाहरणमस्ति गार्गः गार्गम् इति उदाहरणद्वयं तत्र लक्षणम् इत्यर्थे नपुंसकलिङ्गं यजन्तशब्दः गार्गः गर्गादिभ्यो यञ् यजन्तशब्दः अस्ति खलु गार्गः तर्हि गार्गस्य इदं गर्गाणां संख्यः गर्गाणाम् अंकः कोशः इत्यर्थे गार्गः इति शब्दः गार्गशब्दात् किं भवति गार्गस्य इदम् इत्यर्थे गार्गस्य इदम् इत्यर्थे किं भवति तत्र अण् प्रत्ययः भवति अनेन सूत्रेण संघाङ्गलक्षणेषु इति सूत्रेण अण् प्रत्ययः भवति अण् प्रत्ययः भवति चेदपि अकारस्य तत्र यस्य इति च इति अकारलोपः भवति तदनन्तरं पुनः तत्र क्षम्यतां तत्र गार्ग्य इति शब्दः भवति खलु गार्ग्यशब्दः भवति गार्ग्यशब्दात् अण् प्रत्ययः अकारलोपः आपत्यस्य तदधिदे अनाति अनाति इति सूत्रेण यकारलोपः वयं जानीमः तत् सूत्रं वयं पठितवन्तः आपत्यस्य च तद्धिते अनाति इति सूत्रेण यकारस्यापि लोपः भवति तर्हि तत्र किं रूपं भवति गार्गः इति रूपं भवति गार्ग्य गार्ग्य प्लस अण् नकारलोपः अ गार्ग्य अ यस्य इति च इति अकारलोपः गार्ग्य अ अन्तिम यकारस्य तत्र लोपः भवति आपत्यस्य तद्धिते अनाति इति सूत्रेण किं भवति अन्तिम यकारस्यापि लोपः भवति तर्हि गार्ग अ गार्ग सुप्रत्ययरुक्ते विसर्गे गार्गः लक्षणम् इति नपुंसकलिङ्गे तु गार्गम् इति रूपं भवति तत्र सुप्रत्यय अमादेशे पूर्वरूपे गार्गम् इति रूपं भवति गार्गम् इति रूपं भवति एवम् इञ्प्रत्ययान्तस्य उदाहरणमस्ति दाक्षः दाक्षम् इति इञ्प्रत्ययान्तस्य उदाहरणं दाक्षः दाक्षं किमस्ति दाक्ष अत इञ् इति भवति अत इञ् इति सूत्रेण इञन्द दाक्षि शब्दः इञन्द दाक्षि शब्दः दाक्षि शब्दात् अण् प्रत्ययः तस्य इदम् इत्यर्थे दाक्षि अण् यस्य इति च इति इकारलोपः दाक्षि आ एवं समानं दाक्षः इति रूपं भवति दाक्षः इत्यपि रूपं भवति दाक्षम् इत्यपि रूपं भवति तत्र अङ्कशब्दस्य अनन्तरं तत्र द्वयोः किञ्चित् विवरणं दत्तमस्ति अर्थात् अंक अनन्तरं एतयोः द्वयोः परस्पर असम्बन्धो अंकः साक्षात् तु लक्षणम् इति अस्ति तत्र एवं तत्र विवरणं दत्तमस्ति अर्थात् अंक सामान्यतः अंकलक्षणम् इति प्रत्यक्षतया वयं पश्यामः चेत् समानार्थः इव दृश्यते लक्षणमपि चिह्नमस्ति अंकः अपि चिह्नमस्ति द्वयोरपि चिह्नम् इत्येव अर्थः उच्यते परन्तु तर्हि अनयोः भेदः कः पश्यतु अंक इत्युक्ते परस्पर संबंध अभावः यदा
यदा उदाहरणाय यदा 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 तत्र एवमस्ति तद् एकस्य व्यक्तिविशेषस्य परिचयार्थं किमपि स्थापयति तद् वस्तुतः अङ्कः इत्युच्यते अङ्कः इत्युच्यते यदा अत्र कुत्रापि एकम् एतद् अहं दृष्टवान् अङ्गलक्षणशब्दयोः पर्यायत्वात् पृथग्ग्रहणं व्यर्थम् इति चेत् यथा तत्र पश्यतु तत्र मनोरमायां तस्य विवरणम् एकं दत्तमस्ति पश्यतु ननु अङ्गलक्षणशब्दयोः पर्यायत्वाद् पृथग्ग्रहणं व्यर्थं तत्र शब्दः अङ्कशब्दः अनन्तरं तत्र पर्यायशब्दः च किमस्ति तत्र समानमेव अस्ति चेत् तर्हि पुनः किमर्थम् एवम् एतस्य प्रयोगः इति तत्र द्वयं किमर्थम् इति प्रश्नः तर्हि तस्य उत्तरम् आचार्यः वदति पश्यतु तत्र यथा गवादिनिष्ठः तप्तमुद्राविशेषः अङ्कः तस्य हि गोद्वारा स्वामिसम्बन्धः तत्र पुरातनकाले किमपि एवं स्थापयति तस्य एकस्य कर्णे किमपि यदा गावः कर्णे किमपि मुद्रां स्थापयति तेन अवगन्तुं शक्यते एषा गौ एतस्य अस्ति इति अर्थात् तस्य स्वामित्व अवगमनाय तदेव वदति गवादिनिष्ठ तप्तमुद्राविशेषः तप्तमुद्रा इति तद् तपनं कृत्वा स्थापयति तस्य तेन कारणेन तत्र तस्य हि गोद्वारा स्वामिसम्बन्धः तद् तस्य हि गोद्वारा स्वामिसम्बन्धः भवति अर्थात् तेन किं भवति तद् तेन किं भवति इत्युक्ते तस्य स्वामी कः अस्ति इति अवगन्तुं शक्नोति तद् मुद्रां दृष्ट्वा तदेकैकस्य एकैकमुद्रस्य यदि बहूनां गवां समूहे तर्हि एषः एतस्य गौ अस्ति एतस्य एषा गौ अस्ति इति अवगन्तुं शक्नोति तद् अङ्कमस्ति तद् प्रत्येकं भिन्नं भवति तेन कारणेन अङ्कम् इत्युक्ते परस्पर असम्बन्धः अर्थात् एतद् सर्वसु गोषु एतद् भवति इति नास्ति भिन्नं भवति तर्हि यदा लक्षणमिति तथा नास्ति लक्षणमिति समानं भवति लक्षणमिति सर्वत्र भवति इत्यर्थः लक्षणस्य स्वभावः नाम लक्षणं सर्वत्र भवति यदा किं वदामः वयं तस्य साक्षात् सम्बन्धः भवति तस्य हि यदा पश्यतु विद्याविशेषस्तु देवदत्ते साक्षात् विद्यमानत्वाद् तस्य लक्षणम् इत्यर्थः तद् एक्स्ट्रा स्थापितम् इति किमपि नास्ति तद् विद्याविशेषस्तु देवदत्ते साक्षात् विद्यमानत्वात् अर्थात् तस्य अन्तः अस्ति तत् देवदत्ते अस्ति तत् तेन कारणेन तद् लक्षणम् इति उच्यते तद् एवं एक्स्ट्रा फिट्टिंग नास्ति यदा भिन्नम् आनीय किमपि स्थापितं तथा नास्ति तत्र परस्परसम्बन्धः नास्ति अत्र परस्परसम्बन्धः अस्ति इति भेदः यदा गौ यदा जन्मतः आरभ्य तस्य तद् अङ्कं नास्ति तद् अनन्तरं पुनः स्थापितमस्ति तेन कारणेन तद् भिन्नं लक्षणं नाम तद् नास्ति देवदत्तस्य यदा पश्यतु विद्याविशेषः तु देवदत्ते साक्षात् विद्यमानत्वाद् तस्य लक्षणम् इत्यर्थः तद् भिन्नं भवति लक्षणं भवति इति द्वयोः मध्ये भेदः अस्ति अङ्कलक्षणयोः वस्तुतः प्रत्यक्षतः एवम् उपरि पश्यामः चेत् किञ्चित् समानमेव दृश्यते परन्तु तथा नास्ति तयोः मध्ये भेदः अस्ति सूक्ष्मतया भेदः अस्ति अङ्को नाम परस्पर असम्बन्धः अनन्तरम् अपरं तु अतः परम्परया सम्बन्धः इति परम्परा सम्बन्धः इति वदति परस्पर न परम्परा सम्बन्धः अस्ति परम्परया सम्बन्धः भवति परम्परा सम्बन्धो अङ्कः साक्षात् तु लक्षणं परम्परया सम्बन्धः भवति चेत् अङ्कः साक्षात् तु लक्षणम् इति उच्यते तत्र पश्यतु मुद्राविशेषस्य गोद्वारा स्वामी संबंधः किंचित् इतोपि स्पष्टता आगता किमस्ति एक मुद्राविशेषः सः मुद्राविशेषस्य साक्षात् सः स्वामिनः मुद्रा नास्ति
गोद्वारा स्वामी संबंधः तथा अर्थं स्वीकुर्मः। गोद्वारा स्वामी संबंधः। अपरं तु तथा नास्ति। विद्या अनन्तरं देवदत्तः, तयोः साक्षात् संबंधः, कारण विद्या देवदत्ते अस्ति। अत्र मुद्रा स्वामिनी नास्ति, मुद्रा गवि अस्ति, गोषु मुद्रा अस्ति, परंपरया संबंधः भवति इति अर्थः। रैट्, तथा अस्ति। किञ्चित् अहं किञ्चित् भिन्नं किञ्चित् चिन्तितवान्। अस्तु, स्पष्टः जातः न? स्पष्टः जातः इति मन्ये। अग्रे गच्छामि। परंपरा संबंधः साक्षात् संबंधः इति द्वयम्। इदानीम् अहं किञ्चित् पूर्वमेकं सूत्रं तत्र वयम् उक्तवन्तः। तद् किञ्चित् एकं अङ्कवत् इति एकं सूत्रम् आगतमासीत्, स्मरति वा? किं सूत्रमासीत् तद्? तस्य संख्याम् इदानीं तदा अहम् उक्तवान्, यदा एतत् सूत्रम् आगच्छति तस्य विषये तदा अहं विवरणं करिष्यामि इति। किं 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 सूत्रमस्ति? अङ्कवत् इति लघुसूत्रम् आगतं खलु? स्मरति वा? कृते ग्रन्थे सूत्रसङ्ख्यामहम् अङ्कवत् इति एकं सूत्रं, गोत्रादङ्कवत् इति सूत्रं पश्यतु। गोत्रादङ्कवत् 1459 गोत्रादङ्कवत्। दृष्टम्? गोत्रादङ्कवत् इति एकं सूत्रमस्ति। तत्र अहम् उक्तवान्, यदा गोत्राद् अङ्कवत् प्रत्ययाः भवन्ति इति। अङ्कवत् इत्युक्ते एतदेव, अत्र अङ्गादि यदा प्रत्ययाः भवन्ति तद्वत् तत्रापि प्रत्ययाः भवन्ति इत्यर्थः। अङ्कवत् इत्युक्ते अस्मिन् सूत्रे अङ्कशब्दस्य प्रयोगः अस्ति। तर्हि अङ्कवत् इत्युक्ते यत्र अत्र अङ्गार्थक शब्देभ्यः तत्र कथं प्रत्ययाः, के प्रत्ययाः भवन्ति, ते सर्वे प्रत्ययाः कुत्रापि भवन्ति, तत्र गोत्राद् इत्यपि भवन्ति इति। तत्र वयं दृष्टवन्तः, एतेव शब्दाः तत्र युक्ताः। बैदं, गार्गं, दाक्षम् इत्यादि अण्प्रत्ययान्ताः शब्दाः भवन्ति तत्र। तत्रत्य अङ्कवत् इत्यस्य अर्थः एषः शब्दः। अत्र यद् अस्मिन् सूत्रे यः अङ्कशब्दः अस्ति सः अङ्कशब्दः तत्र स्मर्तव्यम् इत्यर्थः। तर्हि अङ्कवत् प्रत्ययाः भवन्ति इत्युक्ते अत्र अङ्कार्थे ये अङ्कार्थशब्दादि ये प्रत्ययाः भवन्ति, यदा वयं दृष्टवन्तः, यदा अण् प्रत्ययः भवन्ति, अन्येपि प्रत्ययाः भवन्ति तत्र अग्रे, तर्हि बैदशब्दाद् अण् प्रत्ययः इव तत्रापि अण् प्रत्ययः भवति इत्यर्थः। अग्रिमं तत्र घोषशब्दस्य तु अमरकोशे दत्तमस्ति। घोषः आभीरपल्ली स्याद् इति अमरः। घोषः नाम ये नदी यदा समुद्रतीरे ये वसन्ति तेषां भवनानि आभीरपल्ली इत्युच्यते। गङ्गायां घोषः इति भवन्तः श्रुतवन्तः। गङ्गायां घोषः इति स एव घोषः। घोषः इति सामान्यतः धीवराणां, ये धीवराः भवन्ति यत्र समुद्र अथवा नदी तत्र जीवनं कुर्वन्ति तेषां कुटीराणि घोष इत्युच्यते। अग्रे गच्छामः। अग्रिमं सूत्रं शाकलाद् वा इति। शाकलाद् विकल्पेन अन्वा उक्ते अर्थे। तत्र शाकलाद् वा इति द्विपदं सूत्रम्। शाकलात् वा इति द्विपदं सूत्रम्।
संघ अंक लक्षणेषु इति अनुवर्तते, यञः इति अनुवर्तते, अण् इति अनुवर्तते, गोत्राद् तस्य इदं शेषे तद्धिताः इत्यादि सर्वे अधिकाराः यथापूर्वं भवन्ति। विकल्पेन अण् भवति, वैकल्पिकम् अण् विधायकं सूत्रम्। तत्र शकलेन इति, शाकलात् वा, तत्र शकलशब्दात् प्रोक्त अनन्तात् अध्येतृप्रत्ययस्य लुकि शाकलशब्दात् गोत्रचरणात् इति धर्माम्नायोर्वुञः अपवादः अण् इति मनोरमा दीर्घं विवरणम् अस्ति, पश्यतु। शकलशब्दात्, शाकलादिभ्यो इति वयं तत्र पठितवन्तः, भवन्तः स्मरन्ति, तदितः पूर्वम् आगतं। तत्र शकलादिगण पठित तत्र आगतमासीत्। तत्र शकलशब्दात् प्रोक्त अनन्तात्, यदा अध्येता इत्यर्थे वयं तत्र कृतवन्तः, अध्येतृप्रत्ययस्य लुक् लोपः भवति इति वयम् उक्तवन्तः। तदा शाकल इति शब्दः भवति। शाकलशब्दात् गोत्रचरणात् इति सूत्रम् इतः पूर्वं पठितं। तेन सूत्रेण धर्माम्नाययोः वुञ् इति वुञ्-प्रत्ययः विहितः, तस्य अपवादः अस्ति अयम् अण् प्रत्ययः इति तत्र उक्तम्। शकलशब्दात् प्रोक्त इत्यर्थे अण् अनन्तात् तेन प्रोक्तं, शकलेन प्रोक्तम् इत्यर्थे अनन्त शाकलशब्दः, ततः अध्येता तस्य इत्यर्थे अण् प्रत्ययः भवति, तस्य लुक् लोपः भवति, तर्हि शाकल इति शब्दः भवति। तस्य शाकलशब्दस्य गोत्रचरणात् इति सूत्रेण धर्म आम्नाययोर्वुञ् प्रत्ययः भवति, तस्य अपवादरूपेण अण् प्रत्ययः भवति इति तत्र एतस्य अर्थः। तर्हि तत्र किं भवति? षष्ठी तत्र सूत्रार्थः एवं भवति। षष्ठी समर्थ गोत्र प्रत्ययान्त यञन्त शाकलशब्दात्, पुनरपि एकवारं वदामि, सूत्रार्थः अत्र दत्तः नास्ति। षष्ठी समर्थ अत्र नास्ति, अण् वक्तव्य, अण् वा उक्ते अर्थे इत्येव उक्तमस्ति। भवन्तः स्थापयन्तु लिखित्वा। षष्ठी समर्थात् गोत्रप्रत्ययान्त यञन्त शाकलशब्दात् संघ अंक लक्षणार्थे अभिधेये इदम् इत्यर्थे, तस्य इदम् इत्यर्थे अण् प्रत्ययः विकल्पेन स्यात्। विकल्पेन अण् प्रत्ययः स्यात्। विकल्पेन अण् प्रत्ययः स्यात् इति सूत्रार्थः। अंक संख अंक लक्षणे अभिधेये इदमित्यर्थे अण् प्रत्ययः विकल्पेन स्यात् इति सूत्रार्थः। तर्हि तेन किम्? अन्यत् पक्षे चरणत्वात् वुञ् प्रत्ययः। पक्षे इति विकल्पेन तत्र अपरं सूत्रमपि भवति। किं सूत्रमपि भवति? तदभावे वुञ् प्रत्ययः अपि भवति। तेन सूत्रेण तत्पूर्वमेव उक्तमस्ति। तत्सूत्रं किमस्ति? तत्र गोत्रचरणात् इति सूत्रेण पूर्वोक्तविहित वुञ् प्रत्ययः अपि अत्र भवति विकल्पेन। तेन किं भवति? तत्र पश्यतु, शकलेन, पश्यतु किञ्चित् विग्रहवाक्यं पश्यतु। शकलो नाम ऋषिः, शकलेन प्रोक्तं शाकलम्, शाकलम् अधीयते ये इति अधीयन्ते इति शाकलाः। पश्यतु कथं शकलेन प्रोक्तं शाकलं, तद् अधीयते इति शाकलाः। शाकलाः इत्युक्ते शकलेन प्रोक्तं यत्किमपि शास्त्रं तस्य अध्ययनं ये कुर्वन्ति ते शाकलाः। तेषां शाकलानां संखः अंको घोषो वा इत्यर्थे शाकलः इति शब्दः।
तेषाम् इदं शाकलः इति शब्दः अण् प्रत्यये वुञ् प्रत्यये अकादेशः भवति शाकलकः इति रूपं भवति शाकलकः इति रूपं भवति लक्षणे तु क्लीबता भवति लक्षणे तु नपुंसकलिङ्गं भवति शाकलम् इत्यपि रूपं भवति शाकलकम् इत्यपि रूपं भवति लक्षणे तु लक्षणार्थे चेत् नपुंसकलिङ्गं भवति चेत् रूपं शाकलं भवति यदा पूर्वं वयं गार्गम् इति पठितवन्तः अथवा दाक्षम् इति दृष्टवन्तः एवम् अत्र शाकलम् इति भवति वुञ् प्रत्यये तु शाकलकम् इति तदपि भवति एवं शाकलाद्वा इति सूत्रम् अग्रिमं सूत्रमस्ति किमस्ति अग्रिमं सूत्रं छन्दोग औक्थिक याज्ञिक बहुरुच् नट नटात् इति तत्र एवमस्ति छन्दोगौक्थिक याज्ञिक बहुरुच् नटान्यः इति ञप्रत्यय विधायकं सूत्रम् ञप्रत्यय विधायकं सूत्रम् केभ्यः शब्देभ्यः तत्र उक्तं छन्दोग औक्थिक याज्ञिक पश्यतु अत्र संघादयो निवृत्तः अर्थात् वो अर्थः निवृत्तः अस्ति इदानीम् अत्र किं भवति छन्दोगादीनां चरणत्वादिति धर्माम्नायोरिति सम्बध्यते इति अत्र किं भवति अत्र तस्य इदम् इति धर्माम्नायोः इति सम्बध्यते अत्र सूत्रार्थः सूत्रार्थं पश्यतु छन्दोग औक्थिक पुनः किमस्ति याज्ञिक बहुरुच् नट एभ्यः धर्मे आम्नाये च इदं त्वेन ञः प्रत्ययः स्यात् येषाम् इदम् एतम् इदम् एषः आम्नायः अथवा इदम् एषः धर्मः इत्यर्थे तदेव इदं त्वेन अर्थात् एतेषां नटस्य अनन्तरं यदा छन्दोग औक्थिक याज्ञिक बहुरुच् नट येभ्यः धर्मे आम्नाये च इदं त्वेन विवक्षिते अर्थात् तेषां तस्य इदं तस्य एषः धर्मः इदं धर्मः न भवति इदं त्वेन माने तेषाम् एषः धर्मः अथवा तेषाम् एषः आम्नायः इत्यर्थे किं भवति विवक्षिते ञः स्यात् इत्यर्थः तत्र एवं भवति तत्र कथमस्ति छन्दोग शब्दः औक्थिक शब्दः याज्ञिकः बहुरुच् इति कश्चन विभागः बहुरुच इति शब्दः पुनः किमस्ति नटः नट इति शब्दः अत्र पश्यामः वयं किं कथं रूपमस्ति इति पश्यतु छन्दोगानां धर्मः आम्नायः वा छान्दोग्यम् इति छान्दोग्योपनिषत् इति वयं शृणुमः तर्हि अयं छान्दोग्यशब्दः एवं निष्पन्नः छन्दोगानां धर्मः एतेन कारणेन अहं सर्वान् संस्कृतं पठन्तु इति वदन्ति अन्यथा छान्दोग्य उपनिषत् पठन्ति परन्तु छान्दोग्य शब्दस्य निष्पत्तिं न जानन्ति तर्हि कः लाभः छन्दोगानां धर्मः आम्नायः वा छान्दोग्यम् पुरातनकालस्य संस्कृत अध्ययनम् इदानीन्तनकालस्य संस्कृत अध्ययनम् इति भेदः नाम पुरातनकालस्य संस्कृताध्ययनम् आयुर्वेद ट्रीट्मेण्ट् इव आसीत् इदानीन्तनकालस्य संस्कृताध्ययनम् अलोपति ट्रीट्मेण्ट् इव अस्ति भेदः नाम आयुर्वेदे पूर्ण शरीरस्य शास्त्रं शरीरस्य चिकित्सा भवति स्म
अलोपति शास्त्रे शरीरस्य चिकित्सा न भवति, अवयवानां चिकित्सा भवति। संस्कृते इदानीन्तन आधुनिककालाध्ययने किं भवति, एकैकं कम्पार्ट्मेण्टल् विषयान् जनाः पठन्ति। यः साहित्यं पठति सः व्याकरणं न पठति, यः व्याकरणं पठति सः साहित्यं वा दर्शनं वा न पठति, यः दर्शनं पठति सः साहित्यं वा दर्शनं वा न पठति। इत्युक्ते एकः केवलं नेत्रस्य चिकित्सकः, सः नासिकायाः ट्रीट्मेण्ट् कर्तुं न जानीयात्, यः केवलं श्रोत्रस्य ट्रीट्मेण्ट् करोति तस्य नासिकायाः वा मुखस्य ट्रीट्मेण्ट् कर्तुं न जानाति। तेन कारणेन किं भवति, सर्वत्र न्यूनता भवति। पुरातनकाले तथा नासीत्। यदा अस्माकम् अध्ययनकाले वयं किञ्चित् दर्शनशास्त्रमपि पठितवन्तः, किञ्चित् मीमांसाशास्त्रमपि सम्यक् पठितवन्तः, अलङ्कारशास्त्रमपि वयं किञ्चित् पठितवन्तः। तेन कमपि विषयम् अधिकृत्य पृच्छति वयं किञ्चित् वक्तुं शक्नुमः। इदानीन्तनकाले तथा नास्ति। बहु कम्पार्ट्मेण्टल् चलति अध्ययनं। कम्पार्ट्मेण्टल् चलति इति कृत्वा वस्तुतः सिद्धान्तकौमुदी, तर्कसङ्ग्रहः, वेदान्तसारः, मीमांसा परिभाषा अथवा अस्माकं काव्यप्रकाशः, एतत् सर्वग्रन्थाः सर्वैः पठनीयाः, सर्वैः छात्रैः एतत् सर्वं पठनीयं। किमर्थम् इत्युक्ते तदा एव वयम् अग्रे सर्वम् अवगन्तुं शक्नुमः इति मम भाति। तेन कारणेन अहं पश्यामि, आयुर्वेद अलोपति वैद्यकीयसम्प्रदाय इव अस्माकम् इदानीन्तन पुरातनसम्प्रदाययोः अहं तत्र विश्लेषणं करिष्यामि। तेन किं भवति, सप्तपदार्थाः के इति वैयाकरणः अपि इदानीन्तन लेटेस्ट् न जानन्ति। अनन्तरं छान्दोग्य इत्यस्य विष्पत्ति दर्शनछात्राः अपि न जानन्ति। तेन कष्टं भवति अग्रे गत्वा, तद् किञ्चित् परिष्करणीयं भवति। तर्हि छन्दोगानां धर्मः आम्नायो वा छान्दोग्यम् इति अस्ति। तर्हि छन्दोगशब्दात् किं भवति, छन्दोगानां धर्मः इत्यर्थे ऋषि अस्ति, तेषाम् एवं परम्परा अस्ति। छन्दोग ज्ञ इत्यर्थे ञकारस्य संज्ञा भवति आदिवृद्धि छान्दोग या यस्यति च इति अकारलोपे